द्वितीयस्कन्धः अथ दशमोऽध्यायः 10th chapter from sloka 1. विदुर उवाच अन्तर्हिते भगवती ब्रह्मालोकपितामहः प्रजा ससर्जकतिधा दैहिकीर्वाणिसीर्विभुः विदुरोवाच अन्तर्हिते भगवते ब्रह्मालोकपितामहः प्रजा ससर्जकतिधा ये च मे भगवन् पृष्टाः त्वयि अर्था बहुवित्तम तान् वदस्वानुपूर्व्येण चिन्धिनः सर्वसंशयान् उवाच एवं संजोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतः प्रत्याहतान् प्रश्नान् हृदि स्थानत भार्गव मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मनि आत्मानमावेश्य यदाह भगवानजः तद्विलोक्याब्जसम्भूतः वायुना यदधिष्ठितः पद्ममभ्यश्च तत्काल कृतवीर्येण कम्पितम्
तपसा हेधमानेन विद्यया च आत्मसंस्थया विवृद्ध विज्ञान बलः न्यपाद्वायुं सहाम्बसा तद्विलोक्य वियद्यापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राग्लीनान् कल्पितास्मीत्य चिन्तयत् कल्पितास्मीत्य चिन्तयत् पद्मकोशं तदादिश्य भगवत्कर्म चोदितः एकं व्यवांशीत् उरुधा त्रिधा भाव्यं द्विसप्तधा पद्मके कोशं तदादिश्य एतावान् जीवलोकस्य संस्थाभेद समाहृतः धर्मस्य हि अनिमित्तस्य विपाकः परमेष्ट्यसौ विदुर उवाच यदा तबहुरूपस्य हरेः अद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयन प्रभो
उवाच गुणव्यतिकराकारः निर्विशेषो प्रतिष्ठितः पुरुषः तदुपादानम् आत्मानं लीलया सृजते विश्वं वै ब्रह्म तन्मात्रम् संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेन व्यक्तमूर्तिना यथेदानीं तथाग्ने च पश्चादप्येतदीदृशम् सर्गो नवविधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधः प्रतिसङ्क्रमः आद्यस्तु महतः सर्गः गुणवैषम्यमात्मनः द्वितीयस्त्वहमो यत्र द्रव्यज्ञानक्रियोदयः भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान्
चतुर्थ ऐन्द्रियः सर्गः यस्तु ज्ञानक्रियात्मकः वैकारिको देव सर्गः पंचमो यन्मयं मनः षष्ठस्तु तमसः सर्गः यस्त्वबुद्धिकृतः प्रभो षडिमे प्राकृता सर्गा वैकृता नपि मे शृणु रजो भाजो भगवतः लीलेयं हरिमेधसः सप्तमो मुख्य सर्गस्तु षड्विधस्तस्तु संशयः वनस्पत्य औषधिलता त्वत्सारा विरुदो ध्रुवाः उत्स्रोतसस्तमः प्राया अन्तःस्पर्शा विशेषिणः तिरश्चामष्टमः सर्गः सोऽष्टाविंशद्विदो मतः अविदो भूरितमसः घ्राणज्ञा हृद्यवेदिनः श्री हरये नमः।
श्री हरये